अष्टोत्तरशततमः सर्गः। शुभाशुभनिमित्तदर्शनं सरथं सारथिर्रट्टः परसैन्यप्रदर्शनं गन्धर्वनगराकारं समुच्छितपताकिनं योक्तं परमसम्पानैर्वाजिभिर्हेममालिभिः युद्धोपकरणैः पूर्णं पताकध्वजमालिनं ग्रासन्तमिव चाकाशं नादयन्तं वसुन्धरां प्रणाशं परसैन्यानां स्वसैन्यानां प्रहर्षणं रावणस्य रथं क्षिप्रं चोदयामास सारथिः तमापतन्तं सहसा स्वनवन्तं महास्वनं रथं राक्षसराजस्य नरराजो ददर्शः कृष्णवाजिसमायुक्तं युक्तं रौद्रेण वर्चसा ताडित्पताकागहनं दर्शितेन्द्रायुधायुधं शरधरा विमुञ्चन्तं धारसारमिवाम्बुदं तन्दृष्ट्वा महामेघसङ्काशमापतन्तं रथं रिपोः गिरेर्वज्राभिमृष्टस्य दीर्यतः सदृशस्वनं विस्फारयन्वै वेगेन बालचन्द्रनतन्धनुः उवाच मातलिं रामः सहस्राक्षस्य सारथिं मातले पश्य संरब्धमापतन्तं रथं रिपोः यथापसव्यं पतता वेगेन महता पुनः समरे हन्तुमात्मानं तथा तेन कृता मतिः तदप्रमादमातिष्ठन् प्रत्युद्गच्छ रथं रिपोः विध्वंस इतुमिच्छामि वायुर्मेघमिवोत्थितम् आविक्लवसम्भ्रान्तमव्यग्रहृदये क्षणं रश्मिसञ्चारनियतं प्रचोदय रथं द्रुतं कामन्नत्वं समाधेयः पुरन्दररथोचितः योयोत्सोरहमेकाग्रः स्मारये त्वान्न शिक्षये परितुष्टः स रामस्य तेन वाक्येन मातलिः प्रचोदयामास रथं सुरसारथिसत्तमः अपसव्यं ततः कुर्वन् रावणस्य महारथं चक्रोत्क्षिप्तेन रजसा रावणं व्यवधानयत् ततः क्रुद्धो दशग्रीवस्ताम्रविस्फारिते क्षणः रथप्रतिमुखं रामं सायकैरवधूनयत् धर्षणामर्षितो रामो धैर्यं रोषेण लम्भयन् जग्राह सुमहावेगमैन्द्रं युधिशरासनं शरांश्च सुमहातेजाः सूर्यरश्मिसमप्रभान् तादोषोढं महद्युद्धमन्योन्यवधकाङ्क्षिणोः परस्पराभिमुखोर्यो द्रप्तयोरिव सिंहयोः ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः समयुर्द्वैरथं द्रष्टुं रावणक्षयकाङ्क्षिणः सामोत्पेतरथोत्पाता दारुणा रोमहर्षणाः रावणस्य विनाशाय राघवस्य जयाय च ववर्ष रुधिरं देवो रावणस्य रथोपरि वातामण्डिनस्तीक्ष्णाह्यपसव्यं प्रचक्रमः महद्गृध्रकुलञ्चास्य भ्रममाणन्नभस्थले येन येन रथो याति तेन तेन प्रधावति सन्ध्यया चावृता लङ्का जपा पुष्पनिकाशया दृश्यते सम्प्रदीप्तेन दिवसेऽपि वसुन्धरा सन्निर्घाता महोल्काश्च सम्प्रचेरुर्महास्वनाः विषादयंस्थे रक्षांसि रावणस्य तदा हिताः रावणश्च यतस्तत्र सञ्चचालवसुन्धरा रक्षसाञ्च प्रहरतां गृहीता इव बाहवः ताम्राः पीताः सिताः श्वेताः पतिताः सूर्यरश्मयः दृश्यन्ते रावणस्याङ्गे पर्वतस्येव धातवः गृध्रैरनुगताश्चास्य वामान्त्योज्ज्वलनं मुखैः प्रणेदुर्मुखमीक्षन्त्यः संरब्धमशिवं शिवाः प्रतिकूलं मवोवायुरणे पांसून् समाकिरन् तस्य राक्षसराजस्य कुर्वन् दृष्टिविलोपनं निपेतुरिन्द्राशनयः सैन्ये चास्य समन्ततः दुर्विषयस्वनाघोरा विना जलधरस्वनं दिशश्च प्रदिशः सर्वा बभूवुस्तिमिरावृताः पांसुवर्षेण महता दुर्दशञ्च नभोऽभवत् कुर्वत्यः कलहं घोरं शारिकास्त्रद्रथं प्रति निपेतुः शतशस्तत्र दारुखं दारुणारुताः जघनेभ्यः स्फुलिङ्गांश्च नेत्रेभ्यो श्रूणि सन्ततं मोमोचुस्तस्य तुरगास्तुल्यमग्निं च वारि च एवं प्रकारा बहवः समुत्पाता भयावहाः रावणस्य विनाशाय दारुणाः सम्प्रजग्निरे रामस्यापि निमित्तानि सौम्यानि च शुभानि च बभूवुर्जय शंसीनि प्रादुर्भूतानि सर्वशः निमित्तानि च सौम्यानि राघवः स्वजयाय च दृष्ट्वा परमसमृष्टो हतं मेने च रावणं ततो निरीक्ष्यात्मगतानि राघवो रणे निमित्तानि निमित्तकोविदः जगामहर्षं च पराञ्च निर्वृतिं चकारयुद्धे ह्यधिकञ्च विक्रमम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे शुभाशुभनिमित्तदर्शनं नाम अष्टोत्तरशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।